ॐ नमो नमः बुद्धीश्वराय नमो नमः नमो नमः बुद्धीश्वराय नमो नमः नमो नमः बुद्धीश्वराय नमो नमः। ॐ नमो नर्मदा केदारनाथाय नमो नमो नर्मदा विश्वेश्वराय नमो नमः। ॐ नमो नर्मदा सुमेश्वराय नमो नमो नर्मदा नागेश्वराय नमो नमो नर्मदा ओंकारेश्वराय नमो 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 नर्मदा महाकालेश्वराय नमो नमो नर्मदा त्र्यंबकेश्वराय नमो नर्मदा भीमशंकराय नमो नर्मदा कृष्णेश्वराय नमो नर्मदा वैद्यनाथाय नमो नर्मदा मल्लिकार्जुनेश्वराय नमो नर्मदा रामेश्वराय नमो नमः। ॐ नमो नर्मदा संधेश्वराय नमो नर्मदा ईशानेश्वराय नमो नर्मदा ब्रह्मेश्वराय ॐ नमो नर्मदा गोकर्णेश्वराय नमो नर्मदा लिंगराजाय नमो नर्मदा लोकनाथाय नमो नर्मदा कपिलेश्वराय ॐ नमो नर्मदा सर्व विश्वशान्तिकारकाय ॐ नमो नर्मदा नमो नमः नमो नर्मदा ईशानेश्वराय नमो नमो नर्मदा महेश्वराय नमो नमः। हरि ओम्। सन्ताकारं भुजगशयनं पद्मनाभं सरीशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नीलाचल निवास नित्याय परमात्मने बलभद्र सुभद्र जगन्नाथाय ते नमो नमः। ॐ नमस्तेस्तु महामय श्रीपीठेश्वर पूज्यते संगजकरगदास्ते महालक्ष्मी नमस्ते गरुडारूढे कोळासुर भयंकरी सर्व पापहरे देवी महालक्ष्मी नमस्ते। ॐ नमो नारायणाय नमो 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 नारायणाय नमो नमः ब्रह्मेश्वराय नमो नमः ब्रह्मेश्वराय नमो नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। हरि ओम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै गुरवे नमो नमः। ॐ गुरुशंकराय नमो नमः। ॐ नमो नारायणाय नमो नमः। हरि ओम्। ॐ नमो नर्मदा नमो नमः। ॐ नमो नर्मदा बुद्धेश्वराय नमो नमः। नमो नर्मदा बुद्धेश्वराय पञ्चामृतैः स्नानं भवति। ॐ नमो नारायणाय नमो नमस्ते। ॐ श्रीकृष्ण गोविंद हरि मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण सर्वेषां मङ्गलं कुरु प्रभु। जाने जानि नामानि मया पठितानि जानित पठितानि तानि सर्वाणि नामानि धारन्तं मम दातॄणां सर्वेषां मङ्गलं भवतु, सर्वेषां पितृपुरुषोद्धरं भवतु, सर्वेषां मङ्गलं भवतु। यदा भारते युवगोष्ठीनः यथा उत्तरोत्तरं कर्मफलेन उत्तरोत्तरोन्नतिं भवेत् तथैव परं देहि प्रभु। सर्वविश्वशान्तिरस्तु, सर्वेषां मङ्गलं भवतु। विश्वयुद्ध यथा भवति तथैव न भवतु, सर्वेषां मङ्गलं भवतु। हरि ओम्। हरि ओम्। श्रीनारायणाय नमस्ते गरुडारूढे कोळासुरभयङ्करि सर्वपाप महालक्ष्मी नमस्ते। ॐ श्रीनारायणाय नमो नमः। ॐ नारायण शर्करायुक्तेन अभिषेकेन सदा सर्वदा भारते मधुमयं अयं भवेत्। हरि ओं तत्सत्। हरि ओं तत्सत्। हरि ओं तत्सत्।